ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिर्हृदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अधिकथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 58तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् 58तमे पाठे तत्र सर्वादौ मन्थविलोडने इति धातोः मन्थते मन्थेते मन्थन्ते इत्यादीनि रूपाणि अस्माभिः साधितानि। ततः कुतिपुथि लुथिमथि हिंसा क्लेशनयोः इति चतुर्णां धातूनां रूपाणि अपि तत्र साधितानि। ततश्च शिधगत्याम् इति धातोः रूपाणि अपि साधितानि। सेधति सेधतः सेधन्ति इत्यादीनि। ततः तत्र षत्वविधायकं सूत्रम् अस्माभिः पठितं। तत्र निषेधति इत्यादौ उपसर्गात् सुनोति इत्यादिना षत्वम् उच्यते। तत्र सात्पदाद्योः इत्यस्य निषेधस्य बाधनाय उपसर्गात् सुनोति सुवति इत्यादीनि सूत्राणि अत्र पठ्यमानानि वर्तन्ते इति तत्र ग्रन्थकारेण अस्माकं कृते ज्ञापितम्। अतः सात्पदाद्योः इत्यस्य निषेधस्य अप्रवृत्त्यर्थं प्रकृते नाम केषुचन एव स्थलेषु सात्पदाद्योः इत्यस्य निषेधस्तु यत्र उपसर्गात् सुनोति इत्यादीनां सूत्राणां प्रवृत्तिर्न भवति तत्र चरितार्थः, परन्तु येषां धातूनां सन्दर्भे सः निषेधः नापेक्षितः। अतः उपसर्गात् सुनोति सुवति इत्यादीनि सूत्राणि आरभ्यन्ते इत्यर्थः। तत्र उपसर्गात् सुनोति सुवति स्यति स्तौति स्तोभति स्थासेनय सेधस्सित संजसंजाम् इति सूत्रम् अस्माभिः पठितम्। अस्य च सूत्रस्य यानि उदाहरणानि भवन्ति तानि अस्माभिः दृष्टानि। व्याख्यायामपि तत्र एकम् उदाहरणं यदस्य सूत्रस्य प्रदत्तं तद् निषेधति इति तद् अग्रे पठिष्यते। अन्यानि अपि उदाहरणानि तत्र नाम तत्र इत्यादिनिर्देशबलात् नाम इत्यादीनि उदाहरणानि अत्र सम्भवन्ति इति कृत्वा निषीदति इत्यादीनि उदाहरणानि इति इमानि उदाहरणानि तत्र सम्भवन्ति। सदिरप्रत्ययः इत्यस्य निषीदति, उपसर्गात् सुनोति इत्यस्य तु तत्र निषेधति इत्यादीनि उदाहरणानि अपि अस्माभिः काशिकाग्रन्थं पुरस्कृत्य तत्र दृष्टानि। नाम काशिकाग्रन्थः न पठितः, परन्तु तत्र अन्यानि उदाहरणानि यानि उक्तानि वर्तन्ते तानि अपि अस्माभिः एकवारम् अत्र सौकर्यदृष्ट्या स्मृतानि। ततः तत्र सदिरप्रत्ययः इति सूत्रं पठितं। प्रतिभिन्नाद् उपसर्गात् सदेः सस्य शः स्यात् इति च तस्य अर्थः अस्माभिः दृष्टः किल। तदेव निषीदति इति उदाहरणं भवति इति व्याख्यायामपि दृष्टं। ततः तत्र स्तम्भेः इति सूत्रम् अग्रिमम् अस्माभिः आरब्धम्। अस्य तत्र सूत्रस्य अर्थः दृष्टः। नाम अर्थविषये तत्र अर्थविषये एव चिन्तनम् अत्र क्रियमाणं वर्तते। प्रकृते सूत्रे एकमेव पदं भवति, तच्च षष्ठ्यन्तं भवति इति पठितमेव।
इणकोः इति इत्यस्मात् इणः इति अनुवर्तते, अपदान्तस्य मूर्धन्येत्ते इति अधिकारः वर्तते। उपसर्गात् सुनोति सोति इत्यस्मात् सूत्रात् उपसर्गात् इत्यनुवर्तते। सहे साडः सः इत्यस्मात् सः इत्यनुवर्तते। तत्र उपसर्गस्थात् निमित्तात् परतः सौत्रः धातुः यः स्तम्भ इति, तस्य धातोः सकारस्य स्थाने मूर्धन्यादेशः नाम षकारादेशः भवति इति सूत्रस्य अर्थः सामान्यतया अत्र ज्ञातुं शक्यते। तत् मूले उक्तमेव खलु, सौत्रस्य सस्य शः स्यात् नाम शेषपूर्णेन सूत्रार्थः तत्र उक्तः वर्तते। नाम स्तम्भधातोः, स्तम्भ इति यः धातुः वर्तते, सौत्रः धातुः वर्तते, तस्य यः सकारः, तस्य सकारस्य स्थाने षत्वं भवति इत्युक्तं वर्तते। सम्यक्। तत्र अग्रे अस्माभिः पठनीयं वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। उपसर्गादिति उपसर्गस्थादिनः परस्य इत्यर्थः। सदिरिति षष्ठ्यर्थे प्रथमा इत्यभिप्रेत्य आह सदेः सस्येति निषीदतीत्युदाहरणं स्तम्भेः नकारोपधनिर्देशस्य प्रयोजनमाह सौत्रस्येति स्तन्भुस्तन्भु इति सूत्रनिर्दिष्टस्य नोपधस्येत्यर्थः। स हि प्रतिपदोक्तः इति नाम इति इमाः पङ्क्तयः गतपाठस्य अन्ते व्याख्यायाः अस्माभिः दृष्टाः। अयञ्च 58तमः पाठः भ्वादिप्रकरणस्यास्य अस्माकं क्रमे प्रवृत्तः। अधुना तावत् 59तमः पाठः अथवा 59तमः पाठः अत्र अस्माकं क्रमे भ्वादिप्रकरणस्यास्य आरब्धो भवति। सम्यक्। तत्र कथयति, अग्रे किं कथयति इति पश्यामः। ष्टभिः प्रतिबन्धे इत्यस्य तु धातोः इदित्वान्नुमि लाक्षणिकत्वान्न ग्रहणम्। एवं खलु पूर्वमुक्तं खलु। नाम तत्र एतद् सूत्रमस्ति खलु, स्तन्भूस्तुम्भू स्कन्भूस्कुम्भू स्कुम्भश्च, एवं खलु। अस्मिन् सूत्रे योऽयं धातुः निपातितः स्तम्भ इति सः एव अत्र गृह्यते इति सूत्रनिर्दिष्टस्य नोपधस्य इत्यर्थः। कस्य अर्थः अयं कृतः? सौत्रस्य इति। नाम कस्मिन् सूत्रे निर्दिष्टः अयं धातुः, सः अत्र तत् सूत्रमत्र स्मृतम्। स हि प्रतिपदोक्तः, सः प्रतिपदोक्तः वर्तते, लाक्षणिकः नास्ति। नाम साक्षात् सूत्रे उक्तः वर्तते। यत्तु नाम यस्तु ष्टभिः प्रतिबन्धे इति अस्ति धातुः, सम्यक्, तस्य अत्र ग्रहणं नास्ति, तदेव कथयति। इत्यस्य तु धातोः इदित्वान्नुमि, नाम सः तु धातुः इदित् वर्तते। तद् इदितो नुम् धातोः इत्यनेन तत्र नुमागमानन्तरमेव तस्य धातोः सिद्धिः पूर्णतया भवति, एवं खलु। अतः तत्तु लाक्षणिकं वर्तते। नाम लक्षणैः सिद्ध्यति सः धातुः पूर्णतया। लक्षणञ्च इदितो नुम् धातोः इति, एवं खलु। अतः तत्र अयं धातुः अत्र स्तम्भेः इति सूत्रे न गृह्यते। लाक्षणिकता लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणमिति परिभाषाबलात्। सा च परिभाषा अस्माभिः पूर्वं पठिता वर्तते इति वयं जानीमः। समीचीनं। तेन नाम तेन किं? तेन विस्तम्भता इत्यादौ न षत्वम् इति। विस्तम्भते इति अस्ति, तत्र षत्वं न भवति। अन्यथा विष्टम्भता इति अनिष्टं रूपं तत्र स्यादिति भावः। अस्तु,
कथयति उदस्थः स्तम्भोः इति सूत्रे तु मोपधः ग्रहणात् उभयोरपि ग्रहणम् इति। एवं खलु, नाम तत्र सौत्रः धातुः मोपधत्वेन पठितः वर्तते। स्तन्भू स्तुन्भु एवं खलु। नाम अत्र स्तन्भू स्तुन्भु इत्येवं वर्तते खलु सूत्रं। स्तन्भू स्तुन्भु स्कुन्भु स्कुन्भु स्कुन्भ्यश्च कथं तत्र स्तम्भु क्वचित् स्तम्भु इत्यपि स्तम्भु स्तुन्भु स्कुन्भु स्कम्भु स्कुम्भु स्कुन्भ्यश्नुश्च क्वचित् तत्र मकारोपधत्वेनापि अस्य पाठः दृश्यते अस्मिन्नेव सूत्रे। कस्मिन्? स्तम्भु स्तुम्भु स्कन्, परन्तु वस्तुतः स्तन्भु स्तुन्भु स्कन्भु स्कुन्भु स्कुन्भ्यश्च स्कुन्भ्यश्नुश्च एवं रीत्या सूत्रमिदं पठ्यते। अस्तु, पश्यामः किं कथयति। नाम अस्मिन् उदस्थः स्तम्भोः पूर्वस्य तत्र स्तम्भ इति मोपधत्वेन पठितः वर्तते धातुः। तदेव कथयनस्ति इति मोपधग्रहणात् उभयोरपि ग्रहणं, नाम द्वयोरपि अत्र ग्रहणं भवति। कुतः कथितं? मकारस्य उभयत्रापि लाक्षणिकत्वात्। मकारः यः वर्तते तस्य उभयत्रापि लाक्षणिकत्वं वर्तते। उभयत्रापि नाम क्व? उदस्थास्तम्भोः पूर्वस्य इत्यत्र मकारः वर्तते। स्तम्भ इति धातुः यः दृश्यते स्तम्भ इत्यस्मिन् सूत्रे तत्र तु नकारः वर्तते। तर्हि उभयत्र नाम क्व? मकारस्य उभयत्रापि, नाम अयं मकारः उभयत्रापि नाम उभयत्र क्व? स्तन्भु स्तुन्भु स्कन्भु स्कुन्भु एवं खलु। तर्हि अत्र तु नोपधत्वेन एव दृश्यते खलु नकारः। अथवा स्तम्भे इति सूत्रे नोपधस्यापि मोपधस्यापि, नाम नकारोपधस्यापि मकारोपधस्यापि उभयोः अपि ग्रहणं भवति इति वा वक्तव्यं स्यात् वा न वा? परन्तु व्याख्याता तत्त्वबोधिनिकारः किं कथयति इति पश्यामः। कथयति उदस्थास्तम्भो इति सूत्रे मकारोपधग्रहणेन उभयोरपि ग्रहणात् उत्तम्भेः इति द्वयोरपि रूपं तुल्यम् इति। मकारस्य उभयत्रापि लाक्षणिकत्वात् इति। मकारः यः वर्तते सः उभयत्रापि लाक्षणिकत्वं भजते। उपरि किमुच्यते? उदस्थास्तम्भो इति सूत्रे मोपधग्रहणात् उभयोरपि ग्रहणम्। मकारस्य उभयत्रापि लाक्षणिकत्वात्, परन्तु लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव खलु ग्रहणं भवति इति सूत्रे तु मोपधग्रहणात् उभयोरपि ग्रहणं, नाम मोपधग्रहणं तत्र कृतं वर्तते। अतः तस्मिन् सूत्रे ओहो तर्हि अयं विचारः षत्वसम्बद्धः नास्ति इति स्मर्तव्यं। सम्यक्, अयं विचारः षत्वसम्बद्धः नास्ति, सन्धिकार्यार्थः वर्तते। एवं खलु। परन्तु कथयति उदस्थास्तम्भो इति सूत्रे तु मोपधग्रहणात् उभयोरपि ग्रहणं, नाम मोपधस्यापि नोपधस्यापि मकारस्य उभयत्रापि लाक्षणिकत्वात्। नाम यः मकारः वर्तते, एवम् अधुना मम बुद्धौ आयातः विचारः। इतः पूर्वं प्रसङ्गः कस्य आरब्धः वर्तते? ष्टभिः प्रतिबन्धे इत्यस्य धातोः आरब्धः वर्तते खलु। अतः प्रकृते नाम ष्टभिः इत्यत्र यः मकारः लभ्यते सः मकारः लाक्षणिकः वर्तते। एवं खलु। उदस्थास्तम्भोः इति सूत्रे तु मोपधग्रहणात् उभयोरपि ग्रहणं, नाम तत्र मोपधग्रहणं कृतं वर्तते मकार नाम स्तम्भ इति एवं रीत्या धातोः पठनात्।
कथयति मकारस्य उभयत्रापि लाक्षणिकत्वात्, नाम स्तम्भ इति धातौ यः मकारः वर्तते तत्र ष्टभि इति यः धातुः वर्तते तत्र च उभयत्रापि सूत्रद्वारा एव सम्पन्नः भवति अयं मकारः। उदस्थास्तम्भोः पूर्वस्य इत्यत्र मकारः कथं लाक्षणिकत्वेन लब्धः नाम तर्हि अत्रापि मूलतः स्तम्भ इति नोपदः धातुः भवति, तस्य नकारस्य स्थाने अनुस्वारः भवति, अनुस्वारस्य परसवर्णः इत्यनेन तत्र मकारः लभ्यते, यतोहि भकारः परतः वर्तते इति चिन्तयामि। तदर्थं तर्हि स्तम्भु इति यः धातुः वर्तते सः धातुः अत्र ग्राह्यः स्यात्। स्तम्भ इत्यपि ष्टभ इत्यपि धातुः अत्र ग्राह्यः, नाम सौत्रः यः धातुः वर्तते तत्र स्तम्भु स्तुम्भु इत्यत्र यः पठ्यते तस्यापि उदस्थास्तम्भो इत्यत्र ग्रहणं भवति, ष्टभि प्रतिबन्धे इत्यस्यापि तत्र ग्रहणं भवति इति भावः इति अस्याः पङ्क्तेः अर्थः वर्तते। परन्तु किञ्चित् चिन्तनात् परमेव ज्ञातुं शक्तं। सम्यक् भवतु नाम कथयति अग्रे भिन्नः विचारः अस्ति। वयं प्रसङ्गवशात् तत्र उदस्थास्तम्भोः इत्यत्र पठितः स्तम्भधातुः अपि स्मृतः, अतः तत्र सिद्धान्तः अपि अस्माभिः ज्ञातः। तत्र सौत्रः स्तम्भधातुः अपि गृह्यते, ष्टभि इति लाक्षणिकः अपि धातुः गृह्यते, यतोहि तत्र स्तम्भधातुः अपि लाक्षणिकत्वं प्राप्नोति एव, यतोहि नकारस्य अनुस्वारत्वम् अनुस्वारस्य च परसवर्णत्वेन मकारः तत्र स्वीक्रियते। अत्रापि तथा वर्तते एव। अत्र अस्य सूत्रस्य यानि उदाहरणानि यदुदाहरणम् अस्माभिः द्रक्ष्यते तत्रापि एवमेव सौत्रत्वात् मकारः आयाति। सम्यक्। अस्तु, ततः अग्रे कश्चन विशेषः उच्यमानः वर्तते। ननु सदि स्तम्भ्योरप्रतेः इत्येकमेव सूत्रं कुतः न कृतम्? एवं खलु, तत्र सदिरप्रतेः इति एकं सूत्रं वर्तते, ततश्च स्तम्भेः इति च अपरं सूत्रं कृतं। किमर्थं सूत्रद्वयम्? एवं खलु, सदि स्तम्भ्योः अप्रतेः इति खलु वक्तुं शक्यते, एकमेव सूत्रं कथयति तदेव। इत्येकमेव सूत्रं कुतः न कृतम् इत्यतः नाम एकमेव सूत्रमत्र नेष्टं। कुतः नेष्टं? तदाह तत् कथयन्नस्ति। किं कथयति? योगविभाग उत्तरार्थ इति कथयति। मूले उक्तं खलु योगविभागः उत्तरार्थः। नाम अत्र योगविभागः यः कृतः वर्तते सः किं निमित्तः नाम इतः उत्तरतः यत् सूत्रं वर्तते तस्य कृते अपेक्षितः वर्तते। तत्र स्तम्भेः इत्यस्य एव अनुवर्तनं भवतु, प्रति इत्यस्य तु अनुवर्तनं न भवतु, एतदर्थः वक्ष्यति, पश्यामः कथयति इति। योगविभागः उत्तरार्थः नाम सदिस्तम्भ्योरप्रतेः इति सूत्रम् अकृत्वा, नाम एकमेव सूत्रम् अकृत्वा सूत्रद्वयं यत् कृतं तत्र प्रयोजनं वर्तते। तदेव कथयति अवाच्यालम्बनाविदूर्ययोः इति सूत्रे सदेः अननुवृत्त्यर्थः इत्यर्थः। सदिरप्रतेः इत्यस्मात् सदेः इत्यस्य अनुवर्तनं न भवतु। क्व? अवाच्यालम्बनाविदूर्ययोः इत्यत्र मया किमुक्तम्? अप्रतेः तन्न सदेः इत्यस्य अनुवर्तनं न भवतु। यदि एकमेव सूत्रं क्रियेत कथं सदि स्तम्भ्योरप्रतेः इति, तर्हि तदेव सदेः इत्यस्यापि सदि इत्यस्यापि तत्र अनुवर्तनं भविष्यति षष्ठ्यान्ततया। तत्र सदेः च अनुवर्तनं नापेक्षितम्, अतः योगविभागः कृतः। कथयति ननु सदेः अस्वरितत्वात्
आलम्बनाविदूर्ययोः वृत्त्यभावादेव वृत्त्यभावादेव च अनुवृत्त्यभावः सिद्धः इति अस्वरसादाः नाम तदेव सदेः अस्वरितत्वात् नाम सदेः इत्यस्य अनुवर्तनमेव न खलु अपेक्षितं नाम सदेः इत्यस्य अनुवर्तनं नापेक्षितम् इति खलु उच्यमानं वर्तते। अतः सदेः इत्यस्य अनुवर्तनं नापेक्षितम् इति यदि अस्ति तर्हि तत्र सदेः इत्यस्य अस्वरितत्वं ग्राह्यं स्वरितेनाधिकारः इत्युच्यते खलु नाम स्वरितेन अनुवर्तनं भवति अथवा पूर्वं विद्यमानानां पदानाम् अग्रे अधिकारो भवति इति खलु उच्यते। तर्हि प्रकृते तस्य अस्वरितत्वं मन्तव्यम्। अतः अस्वरितत्वादेव तस्य अत्र अनुवर्तनं न भवति। कथयति अस्वरितत्वात् आलम्बनाविदूर्ययोः वृत्त्यभावादेव वृत्त्यभावादेव च इति अपरमपि कारणं नाम आलम्बनाविदूर्ययोरर्थे तत्र सद् इति धातुः न प्रयुज्यते इति कृत्वा च अनुवृत्त्यभावः सिद्धः नाम एतत् कारणद्वयं पुरस्कृत्य प्रकृते अनुवर्तनं न भवति, अनुवृत्तेः अभावः सिद्धः भवति। एवं खलु कथयति इति अस्वरसादाः नाम तर्हि नाम अस्मिन् तत्र नाम सदेः इत्यस्य अनुवृत्तिः न भवतु एतदर्थं योगविभागः कृतः इत्यत्र तत्र विशेषेण प्रयोजनं न पश्यति। यतोहि सदेः इत्यस्य अनुवर्तनं तु प्रकारान्तरैरपि वारयितुं शक्यते। अतः अत्र प्रथमतया उक्ते मते तत्र तथा स्वारस्यम् अथवा रुचिः नास्ति ग्रन्थकारस्य। अतः आह किञ्चेति मूले उक्तं पश्यन्तु किञ्चेति नानुवर्तते इति किञ्च अप्रतेः इति नानुवर्तते। आम् अप्रतेः इत्यस्यापि अनुवर्तनमत्र नापेक्षितं। कथयति स्तम्भेः इत्यत्र अप्रतेः इत्यस्य अनुवृत्तिर्नेष्टा। आम् अवाच्यालम्बन इत्यत्र न स्तम्भेः इत्यत्र अप्रतेः इत्यस्य अनुवृत्तिः न नेष्टा। तस्य पदस्य अनुवृत्तिः अत्र अपेक्षिता एव नास्ति, अनिष्टत्वं स्यात्। कथयति एकसूत्रत्वे तु नाम एकमेव सूत्रं यदि क्रियेत तर्हि तु अप्रतेः इत्यस्य स्तम्भिनापि सम्बन्धः स्यात् इति भावः। नाम स्तम्भ इति यः धातुः अस्ति तेन सह अपि सम्बन्धः स्यात् खलु। सदि स्तम्भ्योरप्रतेः इति यदि कथयामः तदा कथयति अप्रतेः इत्यस्य किमुच्यते स्तम्भ अन्वयः अप्रतेः इत्यस्य स्तम्भावन्वयः नाम स्तम्भौ अन्वयः नाम स्तम्भ इति धातौ अन्वयः वृद्धप्रयोगानुगत इत्याह नाम अप्रतेः इत्यस्य यः अन्वयः वर्तते अप्रतेः इत्यस्य स्तम्भौ अन्वयः एवमेव खलु। अप्रतेः इत्यस्य स्तम्भावन्वयः स्तम्भौ अन्वयः वृद्धप्रयोगानुगतः नाम वृद्धप्रयोगानुसारं भवति इति इत्यतः आह किमाह बहुप्रतिष्ठम्भेति। एवं खलु न पूर्वं किमुक्तं नानुवर्तते किञ्च अप्रतेः इति नानुवर्तते। आं सत्यं अप्रतेः इति अनुवर्तते तर्हि प्रति उपसर्गपूर्वकात् परतः विद्यमानस्य नाम प्रति इति उपसर्गात् परतः विद्यमानस्य स्तम्भधातोः सकारस्य षत्वं न स्यात् इति भावः इति अत्र उच्यते। परन्तु प्रति उपसर्गात् परतः विद्यमानस्य स्तम्भ इति धातोः षत्वं
अपेक्षितम् अस्ति। सम्यक्। अतः तत्र उच्यते, उदाह्रियते बाहुप्रतिष्ठम्भेति काव्यप्रयोगः अस्ति। बाहुप्रतिष्ठम्भ बाहुप्रतिष्ठम्भविवृद्धमन्युः इति। तत्र प्रति उपसर्गपूर्वतया अपि स्तम्भधातोः षत्वम् उच्यते। सम्यक्। इदमेव च उदाहरणं भवति कस्य? स्तम्भेश्च सदिरप्रत्ययः इत्यस्य तु उक्तमेव गतपाठे, निषीदति इत्यादीनि उदाहरणानि भवन्ति। अतः स्तम्भेः इत्यस्य च इदम् उदाहरणं भवति, बाहुप्रतिष्ठम्भविवृद्धमन्युः इति। भारतप्रयोगः अस्ति प्रायः, महाभारतप्रयोगः अथवा काव्ये क्वचित् प्रयुक्तं वर्तते। तर्हि अत्र प्रति उपसर्गपूर्वकादपि पूर्वकात् स्तम्भ इत्यस्य सकारस्य षकार तत्र षकारः षत्वं जातं वर्तते। तदनन्तरं तकारः यः वर्तते तस्य ष्टुः इत्यनेन ष्टुत्वमपि जातं वर्तते इति भावः। सम्यक्। ततः अग्रे उच्यते तत्र तर्हि एतावता अस्माभिः किं दृष्टं वस्तुतः? अत एव योगविभागः कृतः अस्ति इति भावः। कारणद्वयम् उक्तं, योगविभागः उत्तरार्थः इत्येकं कारणं, किञ्च अप्रत्ययः इत्यस्य अनुवृत्तिः स्तम्भेः इत्यत्र न भवतु इति च अपरं कारणं योगविभागस्य वर्तते। एवं किल? अग्रे किं कथयति? ननु इतः प्राक्तनपङ्क्तिः पठिता खलु। अवाचालम्बनविदुर्योः इत्युत्तरसूत्रे सदेह अननुवृत्त्यर्थ इत्यर्थः, ननु सदेर असरित एषापि पङ्क्तिः पठिता। किञ्च नानुवर्तते स्तम्भेः इत्यत्र अप्रत्ययः इत्यस्य अनुवृत्तिर्नेष्ठा इत्यपि पठितम्। एकसूत्रे एषा पङ्क्तिः अपि पठिता। अप्रत्ययः इत्यस्य स्तम्भावान्वयोः वृद्धप्रयोगानुगतः। अस्तु, एतावत् अवाच्च। इदानीम् अग्रिमं सूत्रम् आरभ्य सत्यम्, एतावद् विवरणम् अस्माभिः पठितम्। तर्हि एकं सूत्रं न कृत्वा स्तम्भेः सदिरप्रत्ययः स्तम्भेः इति सूत्रद्वयकरणं यद् वर्तते तत्र अस्माभिः विभिन्नानि प्रयोजनानि अत्र चर्चितान्येव। सम्यक्। इदानीम् अत्र अग्रिमं सूत्रं वयं पठामः। सम्यक्। अग्रिमं च सूत्रं वर्तते एवम्, अवाच्चालम्बनाविदूर्ययोः इति। तत्र पदच्छेदः सूत्रस्य ज्ञेयः। सूत्रे प्रथमं पदं भवति अवात्। एतत् पदं पञ्चम्यन्तं भवति, पञ्चमीविभक्तेः एकवचनान्तं भवति। आलम्बनाविदूर्ययोः इति द्वितीयं पदं भवति, सप्तम्यन्तमिदं पदं भवति। तत्र आलम्बनञ्च आविदूर्यञ्च आलम्बनाविदूर्ये तयोः आलम्बनाविदूर्ययोः एवं रीत्या सप्तम्यन्ततया अयं प्रयोगः उच्यते। इदं पदं वर्तते। तत्र इतरेतरयोगद्वन्द्वसमासः वर्तते। पदद्वयम् अत्र भवति। इणकोः इत्यतः इणः इत्यनुवर्तते, अपदान्तस्य मूर्धन्यः इत्यस्य अधिकारो वर्तते। उपसर्गात् सुनोति सुपति इति सूत्रात् उपसर्गात् इत्यनुवर्तते। स्तम्भेः इति च सूत्रमत्र अनुवर्तते। सहे साडसः इत्यस्मात् सः इति च अनुवर्तते। सम्यक्। व्याख्याता अपि विग्रहं प्रदर्शयन्नस्ति, कथयति आलम्बनञ्च आविदूर्यञ्च कथयति इति द्वन्द्वात् सप्तमी द्विवचनं, सप्तमी विभक्तेः द्विवचनं च वर्तते। एवं खलु। आलम्बनाविदूर्ययोः इति पदे आलम्बनं किम्, आविदूर्यं किम् इति
तत्र तद्विषये अपि द्रक्ष्यामः। अस्तु, आलम्बनं नाम तदेव कस्यचित् आश्रयविशेषः। आविदूर्यं नाम सामीप्यम्। अविदूरस्य भावः आविदूर्यम्, एवं खलु। अग्रे कथयति, व्याख्याता कथयति, आलम्बनं च आविदूर्यं चेति द्वन्द्वात् सप्तमी द्विवचनम् इत्युक्तमेव। अग्रे एतयोः इति मूले पश्यन्तु किमुक्तम्, अवात् स्तम्भयोः एतयोः अर्थयोः षत्वं स्यात्। नाम अव इति उपसर्गात् परतः स्तम्भयः धातुः वर्तते, तस्य स्तम्भधातोः यः सकारः तस्य सकारस्य षत्वं भवति इत्यर्थः। परन्तु अनयोः अर्थयोः एतद् अर्थद्वयं तत्र गम्यमानं स्यात्। किम्, आलम्बनार्थः वा स्यात् आविदूर्यार्थः वा स्यात् इति भावः। कथयति, अपूर्वविधिरयं नाम इतः पूर्वम् अयं विधिः नोक्तः। नाम अनयोः अर्थयोः तदेव अव इत्यस्मात् परतः, तत्र अव इत्यत्र तु निमित्तमपि किमपि नास्ति, अतः इणकोः इत्यस्य अत्र प्रयोजनं नास्ति अनुवृत्तेः, तस्मात् इणः इति स्वीकर्तव्यमिति नास्ति। कथयति, अपूर्वविधिः अयं वर्तते, नाम इतः पूर्वम् एतादृशः विधिः नोक्तः षत्वसन्दर्भे। निमित्तमेव नास्ति यः कोऽपि, नाम इणो प्रत्याहारस्थः वर्णः एव नास्ति क्व अव इत्यत्र। कथयति, इणः परत्वाभावात् अप्राप्तेः, तदेव नाम इणः परतः अत्र सकारः न लभ्यते इति कृत्वा तत्र तदेव नाम षत्वं न प्राप्तं भवति येन केनापि सूत्रेण। अतः अयम् अपूर्वः विधिः वर्तते। नाम अव इत्यस्मात् परतः अपि सकारस्य षत्वम् एतावता केनापि सूत्रेण न विहितं, परन्तु एतेन विधीयमानं वर्तते इति कृत्वा अपूर्वः एषः विधिर्वर्तते इति भावः। अस्य सूत्रस्यापि मूले उदाहरणं न दत्तं वर्तते, अस्माभिः उदाहरणं द्रष्टव्यं वर्तते। किं कथयति, आलम्बने यदा इति। एवं खलु, नाम आलम्बने यथा यथा, नाम आलम्बनार्थे उदाहरणम् एवं भवति। किं, यष्टिम् अवष्टभ्य तिष्ठति इति। एवं खलु, वृद्धः यष्टिम् अवष्टभ्य तिष्ठति, एवम् अत्र उदाहरणं वक्तुं शक्यते। नाम यष्टेः आलम्बनं स्वीकृत्य तिष्ठति इति भावः। स्थलान्तरेपि प्रयोगः भवितुम् अर्हति। लता अथवा वल्लरी दण्डम् अथवा वृक्षम् अवष्टभ्य तिष्ठति इति, अथवा वृक्षम् अवष्टभ्य आरोहति इति। तदेव कथयति, आश्रित्य इत्यर्थः। आलम्बः नाम आश्रयः इति, आलम्बनं नाम आश्रयः। कथयति, आविदूर्यं सामीप्यम्, आविदूर्यं किं भवति, सामीप्यं भवति। यथा अविदूरत्वस्य एव भावः आविदूर्यम् इत्युच्यते एवं किल। अतः अग्रे कथयति, अवष्टब्धा गौहौ इति। तत्र नाम एषा गौः समीपे वर्तते, दूरे नास्ति इत्यर्थः। अतः अवष्टब्धा, तत्र अव इत्यस्मात् परतः तदेव स्तम्भ इति धातोः, एवं खलु, स्तम्भ इति धातोः क्तप्रत्ययो भवति। अवष्टभ्य इत्यत्र तु क्त्वा प्रत्ययः भवति, तस्य स्थाने ल्यब् भवति। अतः अत्र धातोः नकारस्य लोपः भवति, अनिदितां हरोधायाः क्ङिति, एवं खलु। नकारलोपे सति एवं रीत्या उदाहरणं लभ्यते, यष्टिम् अवष्टभ्य अथवा
गौः अवष्टब्धा इत्येवं रीत्या तदेव कथ्यते। निरुद्धा सति समीपे आस्ते इत्यर्थः। एवं खलु, नाम निरुद्धा नाम समीपम् आगच्छ चरणं कुरु, तथापि समीपम् आगत्य एव तिष्ठति या गौः, सा गौः अवष्टब्धा गौः इत्युच्यते। अतः गवां पालनं यदि भवन्तः कुर्वन्ति, तासां चारणं यदि कुर्वन्ति, तर्हि एतद् उदाहरणमपि स्मरन्तु। यद्यपि गोः सन्दर्भे एव इदम् उदाहरणं प्रयोज्यमिति नास्ति, अवष्टब्धा पुत्री इत्यपि भवितुम् अर्हति, अथवा अवष्टब्धः दुर्जनः इत्यपि भवितुम् अर्हति, यत्किमपि। स्त्रीलिङ्गे एव च अत्र उदाहरणमस्ति इत्यपि नास्ति। अतः अस्माभिः तत्र प्रयोगस्य क्षेत्रं तत्र वर्धनीयं भवति। अस्तु, ततः अग्रे पुनः अत्र सूत्रम् अस्ति, षत्वविधायकमेव, तच्च एवं वेश्च स्वनो भोजने इत्यस्ति। अस्य सूत्रस्य पदच्छेदादिकम् अस्माभिः द्रष्टव्यं वर्तते। एवं खलु, तत्र वेश्च इति प्रथमं पदं भवति। वेः इति पदं पञ्चम्यन्तं भवति। पञ्चमी विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। स्वनः इति षष्ठ्यन्तं भवति। षष्ठीविभक्तेः एकवचनान्तं भवति स्वन् इति शब्दस्य। भोजने इति सप्तम्यन्तं पदं भवति। सप्तमी विभक्तेः एकवचनान्तं भवति। सम्यक्। ततः तत्र किं कथयति व्याख्याता इति पश्यामः। अवाद् इति अनुकर्षणार्थश्चकारः नाम वेश्च इत्यत्र अव इत्यस्यापि अनुकरणं तत्र अनुकर्षणं भवतु। अव इत्यपि अत्र स्वीकृतं भवतु गतसूत्रात्, तदर्थं चकारपाठः कृतः वर्तते इति भावः। सम्यक्। तदाह व्यवाभ्यामिति। व्यवाभ्यां नाम विश्च अवश्च व्यवौ ताभ्यां व्यवाभ्यां व्यवाभ्यां स्वनतेः सस्यशः स्यात् भोजने। एवं खलु, नाम वि अपि च अव इति आभ्याम् उपसर्गात् परतः उपसर्गाभ्यां परतः स्वन् इति धातुः यदि अस्ति, तर्हि स्वन् इति धातोः सकारस्य स्थाने षकारः भवति। तत्र वि उपसर्गपूर्वकस्य उदाहरणं प्रस्तौति व्याख्याता। मूले तु न प्रस्तुतं, मूले यत्र आगमिष्यति तत्रैव अग्रे तद् उदाहरणं प्रदास्यते। कथयति विष्णविति नैव किं विष्वणति इति स्वनति इति प्रयोगः भवति खलु। तत्र वि उपसर्गः योजितः चेत् वि इत्यस्मात् परतः विद्यमानस्य स्वन् इत्यस्य सकारस्य षत्वं भवति। स्वन् इत्यस्य सकारः षत्वं प्राप्नोति चेत् ततः परतः विद्यमानः नकारः अपि णत्वं प्राप्नोति। विष्वणति। अव इति उपसर्गः पूर्वं भवति यदि, तर्हि अवष्वणति इति च रूपं तत्र सिद्धं भवति। अवस्वनति अवष्वणति। तत्र अव उपसर्गे सत्यपि तत्र षत्वं भवति इति वेः स्वनो भोजने इत्यनेन भोजनार्थः गम्यमानः स्यात् इति तु अस्ति। विष्णवति विष्वणति अवष्णवति अवष्वणति इति कथयति सशब्दं भुङ्क्ते इत्यर्थः। ओह्, अत्र स्वनशब्दः स्वनधातुः शब्दार्थपरकः वा इति भाति।
अतः अत्र अर्थः नाम विश्वणति अवश्वणति इत्यस्य अर्थः उक्तः वर्तते। सशब्दं भुङ्क्ते नाम शब्दं कृत्वा खादति नाम कञ्चन कञ्चन किमपि किमपि शब्दं तत्र कुर्वन् भवति इति भावः। एवं खलु कथयति अट्कुवाङ् इति णत्वं नाम तदेव विश्वनति इति भवति खलु। तदनन्तरम् अवश्वनति इत्यत्र उभयत्रापि नकारः यः वर्तते धातोः तस्य नकारस्य स्थाने णत्वम् अट्कुवाङ् इति सूत्रेण भवति इति भावः। सम्यक्। अग्रे उच्यते परिनिविभ्यः नाम सूत्रं वर्तते। वेश्च स्वनो भोजने इति सूत्रगतः विशेषः अत्र सम्पन्नो भवति। इदानीं सूत्रं तत्र द्रष्टव्यं वर्तते। सूत्रम् एवं परिनिविभ्यः सेवसितसय सिवु सह सुटस्तुस्वञ्जाम् एवं रीत्या वर्तते। तत्र परिनिविभ्यः इत्यत्र पञ्चमी विभक्तिः बहुवचनं च भवति। सेवसितसय सिवु सह सुटस्तुसञ्जाम् इत्यत्र षष्ठी विभक्तिः भवति, बहुवचनं च भवति। कथं विग्रहः? आदौ प्रथमस्य पदस्य विग्रहं पश्यामः। परिनिविभ्यः परिश्च निश्च विश्च परिनिवयः तेभ्यः परिनिविभ्यः इतरेतरयोगद्वन्द्वसमासः अस्मिन् पदे भवति। कथयति नाम अग्रे द्वितीयं पदं वर्तते सेवसितसय इति। तत्रापि इतरेतरयोगद्वन्द्वः एव वर्तते। विग्रहः कथं? सेवश्च सितश्च सयश्च सिवुश्च सहश्च सुट्श्च स्तुश्च स्वञ्ज च। अत्र इतरेतरयोगद्वन्द्वः वर्तते। सेवसितसय सिवु सह सुटस्त्वञ्जः तेषां सेवसितसय सिवु सह स्तुस्वञ्जाम् इति। ततः प्रकृते किं किम् अनुवर्तते इति द्रष्टव्यं। तदनन्तरं सूत्रार्थः द्रष्टव्यः इति चेत् इण्कोः इत्यस्मात् इणः इत्यनुवर्तते। अपदान्तस्य मूर्धन्यस्य अधिकारः वर्तते। उपसर्गात् सुनोति सुवति इत्यस्मात् सूत्रात् उपसर्गात् इत्यनुवर्तते। सहे साडः सः इत्यस्मात् च सः इति अनुवर्तते। सम्यक्। अतः अत्र तदेव नाम सूत्रार्थः अधुना द्रष्टव्यो वर्तते। मूले उच्यते पश्यन्तु। परिनिविभ्यः परिनिवि एते उपसर्गाः वर्तन्ते खलु। कथयति परिनिविभ्यः परेषामेषां सस्यशः स्यात्। एतेभ्यः त्रिभ्यः उपसर्गेभ्यः परतः सेवादयः ये धातवः वर्तन्ते ते यदि सन्ति तर्हि तेषां सकारस्य षत्वं भवति इत्युच्यते। कथयति व्याख्यातारं पश्यामः। सेवेत्यकारः उच्चारणार्थः। तत्र अकारः उच्चारणार्थकः उक्तः वर्तते। कथयति शेवृसेवायाम् इति धातोर्ग्रहणं नाम अत्र सेव् इत्यनेन शेवृधातुः सेवार्थपरकः ग्राह्यः इति। अग्रे उच्यते परिषेवते इति। परिउपसर्गपूर्वक तदेव सेव इति धातुः भवति। तस्य षत्वं भवति। परिषेवते नि उपसर्गपूर्वक निषेवते वि उपसर्गपूर्वक विषेवते। एवं रीत्या अन्ये अपि धातवः ग्राह्याः तेषां च उदाहरणानि अत्र ज्ञेयानि। तानि च अनुपदमेव अग्रे वक्ष्यन्ते। एवं खलु व्याख्याता अपि कथयन्नस्ति वा इति पश्यामः। कथयति
सित इत्यनेन सित इत्यस्य चर्चां कुर्वन् सित इत्यनेन शिधबन्धने नैव षियबन्धने इति क्तान्तस्य ग्रहणम् इति क्तप्रत्ययान्तस्य अत्र ग्रहणं वर्तते कथयति अस्यैव धातोः एरजन्तः वा पचाद्यजन्तः वा सयशब्दः नाम अयं यः धातुः वर्तते कः षी धातुः तस्य एव अच् प्रत्ययान्तः अथवा पचाद्यच् इत्यनेन यः अच् विधीयते तद् अच् प्रत्ययान्तो वा सयशब्दः अत्र गृह्यते अतः कथं क्तान्तस्य षि अथवा सि इति धातोः विषितः विषयः नाम तस्य विषितः इति रूपं भवति सय इत्यत्र तु विषयः इति रूपं भवति विषयः इति उदाहरणं विषितः इति तत्र सित् इत्यस्य उदाहरणं भवति सय इति विषयः इति सय इत्यस्य उदाहरणं भवति सम्यक् सय सिवु अस्ति अग्रे खलु तदर्थं व्याख्यातः कथयति शिवु सन्तु तन्ताने नाम अयं सन्तु तन्तानार्थपरकः धातुः वर्तते तत्र परिशीव्यति इति उदाहरणं भवति परिउपसर्गपूर्वं तद् सिव् धातोः सीव्यति उदाहरणं भवति खलु दैवादिकः सः गणः सः धातुः अतः परिसीव्यति इत्यवस्थायां परि इत्यस्मात् परतः स इत्यस्य परिनिविभ्यः सेवसित् इत्यादिना सूत्रेण षत्वं भवति परिशीव्यति इति सिद्धं भवति ततः शहमर्षणे परिषहते इति तत्र शः इत्यस्य सः इति अवशिष्यते सहते इति रूपं सहते सहेते सहन्ते इत्येवं रीत्या रूपाणि भवन्ति खलु अतः अत्र षत्वे सति परिषहते इति रूपं सिद्धं भवति सः इत्यस्य विषये अपि उक्तं सूत्रे किमस्ति अग्रे पश्यन्तु सुट् इति वर्तते तद्विषये कथयन्नस्ति सुट् आगमः नाम अयम् आगमः वर्तते सम्परिभ्यां करोतु भूषणे इति खलु उच्यते अतः तस्य परि इति उपसर्गात् परतः कृधातुः यदि भवति तर्हि सुडागमः भवति परन्तु तस्य षत्वं केन वक्तव्यम् इति चेत् एतेन केन परिनिविभ्यः सेवसितसयस्यु सः सुट्स्त्वसंज्ञा इत्यनेन षत्वम् उच्यते अतः परिष्करोति इति रूपं सिद्धं भवति तदनन्तरं एतत् सुडागमविषये उदाहृतं सुरः अनन्तरं किमस्ति मूले स्तु इति स्वञ्ज इति च कथयति व्याख्याता स्तु स्वञ्जोः उपसर्गात् सुनोति इत्येव सिद्धे शिवादिनामिति विकल्पबाधनार्थं पुनर्वचनम् एवं खलु स्तु स्वञ्ज इति वा न वा तर्हि स्तु इति धातोः उदाहरणमत्र किं भवितुमर्हति अग्रे दीयमानं वर्तते वा अग्रे नास्ति इति चिन्तयामि तथापि सकृत् पश्यामः कथं सूत्रं परिनिविभ्यः तत्र काशिकायाम् उदाहरणानि लभ्येरन् निषयः विषयः सिव् परिशीव्यति निशीव्यति एवं साधितानि खलु सः परिषहते इति विषहते पर्यषहत न्यषहत इत्यादीनि भवन्ति तदनन्तरं सुट् इत्यस्य परिष्करोति इति खलु स्तु इत्यस्य परिष्टौति एवम् अत्र न दृश्यते खलु व्याख्यायामपि स्तु संजोः उपसर्गादिति इत्येव सिद्धे शिवादिनामिति विकल्पार्थं पुनर्वचनम् अस्तु तर्हि किमायातं तत्र परिष्टौति इति लभ्यते एवं खलु ततः अग्रे अत्र द्रष्टव्यं स्वञ्ज इत्यपि धातुः वर्तते खलु अतः तत्र परिष्वजते निष्वजते विष्वजते इत्यादीनि च रूपाणि अग्रे अनुक्रमेव अस्माभिः साधयिष्यन्ते सम्यक् अधुना व्याख्याता किं कथयति पश्यामः स्तु स्वञ्जोः उपसर्गात् सुनोति इत्येव सिद्धे शिवादिनां वा इति विकल्पबाधनार्थं पुनर्वचनं शिवादिनां वा इत्यनेन विकल्पः उच्यते सोऽपि विकल्पः अस्माभिः अग्रे पठिष्यते परन्तु अत्र सः विकल्पोऽपि नापेक्षितः इति कृत्वा पुनः इदं वचनम् अत्र क्रियते इति भावः
सम्यक्। तर्हि अयं कश्चन विशेषः अत्र सम्पन्नः भवति। एतावन्ति सूत्राणि उक्त्वा अधुना उपसर्गात् सुनोति सुपति इत्यस्य मूले एकम् उदाहरणं यच्छन्नस्ति। किं? निषेधति इति इत्यस्ति। तर्हि नि इति तदेव उपसर्गपूर्वकात् षिधधातोः धात्वादेशः स इत्यनेन सेद् इति भवति। सेधति इति रूपम् इति क्रियापदं सिद्धं भवति। तत्र नि इति उपसर्गः अस्ति। यदि तर्हि उपसर्गात् सुनोति सेवति खलु। उपसर्गात् सुनोति सुवति स्यति स्तौति स्तोभति स्थासेनय सेधसि च सञ्जसंज्ञाम् इत्यनेन सूत्रेण षत्वं भवति। किम् उदाहरणं? निषेधति इति उदाहरणं साध्यते। सम्यक् इत्यस्ति। इदानीम् अग्रे तदेव नाम षत्वविधानसम्बद्धमेव किञ्चन इतोपि सूत्रम् उच्यमानं वर्तते। कथयति? प्राक्सितादड्व्यवायेऽपि इति अस्ति सूत्रम्। तत्र प्राक् इति अव्ययपदं भवति, एवं खलु। ततः सितादड्व्यवायेऽपि इति द्वितीयं पदं भवति। नैव, सितात् इति द्वितीयं पदं भवति। सितात् इति पञ्चमी विभक्तेः एकवचनान्तं भवति। सम्यक्। ततः अड्व्यवायेऽपि अड्व्यवाये इति अपरं पदं भवति। सप्तम्यन्तं च तत्पदं भवति। सप्तमी विभक्तेः एकवचनान्तं भवति। अपि अपि इति अव्ययपदं भवति इत्यस्ति। एवं तर्हि प्रकृते प्रागड्व्यवायेऽपि इति सूत्रं यद् वर्तते तत् सूत्रं 63तमं सूत्रं वर्तते अत्रैव षत्वप्रकरणे, एवं खलु। वा न वा? सा उपसर्गात् सुनोति सुपति इत्यतः अपि प्राक्तनं सूत्रं वर्तते इदम्, एवं वा न वा? तर्हि प्रकृते अपि च 64तमं सूत्रं किं भवति? स्थादिष्वभ्यासेन चाभ्यासस्य। 65तमं किम् अस्ति? भवतां पुरतः अष्टाध्यायी अपि स्यात्। उपसर्गात् सुनोति सुवति इति। ततः सदिरप्रत्ययः, ततः स्तम्भेः, ततः अवाच्यालम्बनाविदूर्ययोः, ततः वेश्चस्वनो भोजने, ततः परिनिविभ्यः सेवसीत् इत्यादि सूत्रं। इदानीं एभ्यः सूत्रेभ्यः सर्वेभ्यः पूर्वं यत् पठितम्, एवं खलु, प्राक्सितादड्व्यवायेऽपि इति, तद्विषये उच्यमानं वर्तते। प्राक् इति मया उक्तमेव अव्ययं वर्तते। सितात् इति पञ्चम्यन्तं वर्तते। अड्व्यवाये इति अटो व्यवायः अड्व्यवायः, तस्मिन् अड्व्यवाये अपि इति अव्ययपदं भवति इत्युक्तमेव। सम्यक्। व्याख्याता कथयति, उपसर्गात् सुनोति इति सूत्रे स्थाधातुमारभ्य उपसर्गात् सुनोति सुवति स्था सेनय, एवं खलु उक्तं। तत्र कथयति स्थाधातुमारभ्य परिनिविभ्यः सेवसिति इति सितशब्दात् प्राग् ये धातवः उपात्ताः नाम गृहीताः, तेषु दशसु इत्यर्थः इति भावः, एवं खलु। प्राक्सिताद् अड्व्यवायेऽपि, यदि उपसर्गात् सुनोति सुवति स्यति स्तोभति स्तौति स्तोभति स्था इति। तर्हि अत्र किमुच्यते? उपसर्गात् सुनोति इति सूत्रे स्थाधातुमारभ्य परिनिविभ्य सेवसि, परिनिविभ्य सेवसिति इत्यत्र सित् इत्यतः पूर्वमिति तु उक्तम्, इति तु अवगतं। परन्तु प्राक्सितादड्व्यवायेऽपि इति एतावता एव सूत्रिते। तत्र
स्थानम् आरम्भः स्थाधातोः एव इति कुतः एतस्यापि रहस्यस्य अनावरणमग्रे भविष्यति। अस्तु पश्यामः सद्यः अग्रे पठामः। उक्तमेव प्राक्सितावृट् सुनोत्यादयः इति उपसर्गात् सुनोति इति सूत्रोपात्ताः इत्यर्थः। तेषामिति नाम पञ्चदश एते भवन्ति इति भावः। मया अग्रिमा एव पङ्क्तिः पठिता प्रायः पूर्वं भ्रमवशात्। प्राक्सितादव्यवायेपि इति यत्र सूत्रं व्याख्यायाम् उक्तं ततः अग्रे पुनः पठन्नस्मि, अतः तत्र अवधानं कुर्वन्तु कृपया। कथयति सुनोत्यादयः, यतोहि सूत्रार्थः आदौ उक्तः खलु, सः द्रष्टव्यः। मूले पश्यन्तु, सेवसिति इति सितशब्दात् प्राक् नाम परिनिविभ्यः इत्यत्र यः सितशब्दः पठितः ततः प्राक् ये सुनोत्यादयः सन्ति, उपसर्गात् सुनोति इति सूत्रोपात्ताः इति सुनोत्यादयः वर्तन्ते, तेषाम् अड्व्यवायेऽपि षत्वं स्यात्। नाम अड्व्यवाये सत्यपि षत्वं भवति। विषयः समाप्तः खलु। अहं तु पश्चात् नाम अग्रेव गतवान् आसम् स्थादिष्वभ्यासेन चाभ्यासस्य इति भ्रमवशात् व्याख्यायाम्। अतः न कृपया पूर्वमुक्तं सर्वं परिष्कुर्वन्तु। इतः पुनः वदन्नस्मि क्रमशः तदेव व्याख्याम् अनुसृत्य। उपसर्गात् सुनोति इति सूत्रोपात्ताः इति शेषः। कथयति तेषामिति नाम तेषां पञ्चदशानां, नाम ततः उपसर्गात् सुनोति इत्यत्र सुनोति इत्यतः आरभ्य प्राक्सितादव्यवाय परिनिविभ्यः सेवसित् इति सित् इत्यतः पूर्वं यदि वयं गणनां कुर्मः तर्हि 15 धातवः भवन्ति। कति? 15। कथयति पञ्चदशानाम् इत्यर्थः। सस्य शः स्यात्, नाम सकारस्य षत्वं भवति इति भावः। उदाह्रियते किं? न्यषेधत् इति मूले पश्यन्तु। न्यषेधत् कथयति अकारेण व्यवहितत्वात् परत्वाभावात् इणः परत्वाभावात् अप्राप्तौ वचनम् इति। एवं किल? असेधत् इति लङः प्रयोगः भवति खलु। नि उपसर्गः योजितश्चेत् कथमायाति? नाम यण् भवति। न्यसेधत्, तत्र यणः अनन्तरम् अकारेण व्यवधानं लभ्यते खलु। स च अकारः अडागमद्वारा लभ्यते खलु अत्र लङ् लकारे, अतः तेन व्यवधानं भवति। तस्मात् किं? तस्मात् इणः परत्वं न भवति। कस्य? सेधति इत्यत्र सकारस्य। निषेधति इत्यादिषु यथा साक्षात् इणपरत्वं लभ्यते, अत्र तथा नास्ति। अत्र तु अडाव्यवधानं कृतं भवति। सम्यक्। कथयति इणः परत्वाभावात् अप्राप्तौ वचनम्। एवं खलु। नामत्र प्राप्तं न भवति, अप्राप्तौ इदं वचनम् आरभ्यते। नाम उपसर्गात् सुनोति इत्यादिभिः सूत्रैः षत्वं न प्राप्तं भवति, अतः कृत्वा इदं सूत्रम् आरभ्यते इति भावः। न्यषेधत् न्यषेधत् इति मूले लुङः प्रयोगः वर्तते। न्यषेधीत् इति नैव, न्यषेधत् इति लङः प्रयोगः वर्तते। न्यषेधीत् इति लुङः प्रयोगः वर्तते। न्यषेधिष्यत् इति च लृङः प्रयोगः वर्तते। अतः सर्वत्रापि अडागमकारणात् लुङ् लङ् लृङ्, प्रकृते लङ् लुङ् लृङ् एवं रीत्या क्रमशः क्रियापदानि वर्तन्ते। तत्र अडागमकारणात् अकारः भवति, तेन व्यवधानं क्रियते। तद्व्यवधानकारणात् उपसर्गात् सुनोति इत्यादिना सूत्रेण तत्र षत्वं न लब्धं भवति, अतः तत् षत्वं भवतु एतदर्थम् अत्र इदं सूत्रम् आरब्धं वर्तते इति भावः। सम्यक्। अग्रे कथयति अभ्यशृणोत् इति अपि उदाहर्यम्। शृणोत् इत्यपि उदाहरणम्। अभ्यशृणोत् इति उपसर्गात् सुनोति सुवति। सद्यः तु षिद् धातुः एव स्वीकृतः खलु। तत्र प्रथमः धातुः सु इति धातुः, सुनोति इति भवति खलु तस्य। अतः तत्र लङि असुनोति इति भवति। तत्र अभिउपसर्गः योजितः यदि यण् भवति, पुनः तत्र अकारेण व्यवधानं क्रियते,
ततः उपसर्गात् सुनोत्सु इत्यादिभिः तत्र षत्वं न प्राप्तं भवति, अतः इदं सूत्रम् आरभ्यते। एवमेव अत्र अन्यानि अपि उदाहरणानि द्रष्टुं शक्यन्ते। सम्यक् तानि च अनुपदमेव अग्रे यथा प्रसङ्गानुरोधं व्याख्यास्यन्ते। एवं खलु। अतः अद्यतनपाठे तावत् अयमेव विशेषः अत्र पठ्यते। अत्रैव पाठोऽयम् उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च भुहादिप्रकरणस्यास्य अस्माकं क्रमे अयम् ऊनषष्टितमः पाठः अथवा नवपञ्चाशत्तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।